ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ इन्द्र आग्नेयुवं सुनः सहन्तादासथो रयिं येन दृळ्हा समत्स्वा वेळुचित्साहिषीमह्यग्निर्वने एव वात इन्नभन्तामन्यके समे न हि वा आं वव्रजा आमहेथेन्द्रमिद्यजामहेशविष्ठं नृणान्नरम् स नः कदाचिदर्वतागमदावाजसातये गमदा मेधसा आतये नभन्तामन्यके समे ता हि मध्यंभराणामिन्द्राग्नी अधिक्षितः ता उ कवित्वना कवि पृच्छ्यमा आनासखीयते सन्धीतमश्नुतन्नरा नभन्तामन्यके समे अभ्यर्चनभाकवदिन्द्राग्नी यजसा आगिरा ययोर्विश्वमिदं जगदियं द्यौः पृथिवी मह्यो उपस्थे बिभृतो वसुनभन्तामन्यके समे प्रब्रह्मा आणिनभाकवदिन्द्राग्निभ्या आमिरज्यता या सप्तबुध्नमर्णवं जिह्मवा आरमपोर्णुत इन्द्र एषा आन ओजसा नभन्तामन्यके समे अपि वृश्च पुराणवद्व्रतते एरिव गुष्पितमोजो ओदासस्य दम्भया वयं तदस्य संभृतं वस्विन्द्रे एण विभजेमहि नभन्तामन्यके समे यदिन्द्राग्ने जना इमे विह्वयन्ते तना गिरा अस्माके एभिर्नृभिर्वयं सा असह्याम पृतन्यतो वनुयाम वनुष्यतो नभन्तामन्यके समे यानुष्वेता ववो दिव उच्चरा आत उपद्युभिः इन्द्राग्न्योरनु व्रतमुहा आनायन्ति सिन्धवो यान्त्से ऐं बन्धादमुञ्चतान्नभन्तामन्यके समे पूर्वेष्ट इन्द्रोपमातयः पूर्वेरुतप्रशस्तयः सोनो हिन्वस्य हरिवः वस्वो वीरस्यापृचो यानुसाधन्तनो धियो नभन्तामन्यके समे तं शशेतासु वृत्तिभिस्त्वेषं सत्त्वा आनमृग्मियम् उतो नु चिद्य ओजसा शुष्णस्याण्डानि भेदति जेषत्स्वर्वतेरपो नभन्तामन्यके समे तं शशेतास्वध्वरं सत्यं सत्त्वा आनमृत्वियम् उतो नु चिद्य ओहत आण्डा शुष्णस्य भेदत्यजैस्वर्वतेरपो नभन्तामन्यके समे एवेन्द्राग्निभ्या आं पितृवन्नवे एयो मन्धातृवदङ्गिरस्वदवाचे त्रिधातुना शर्मणा पातमस्मान् वयं स्या आमपतयोरयेणाम्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।